श्री शनैश्चर रक्षास्तव नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरोमे भास्करी पातु फालं चायासुतोवतु कोटराक्षो दृशौ पातु शिकिकण्ठनिभाश्रुती घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोवतु ग्रहराजः कटिं पातु रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं सौरेर्नामबलैर्युताम् सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः इति श्रीशनैश्चररक्षास्तवः श्री, श्री, श्री शनिरुवाच क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजम् छायामार्ताण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयन्तु भयम् तस्य स्वप्नेऽपि न भविष्यति इति श्रीभविष्यपुराणे उत्तरपर्वे चतुर्दशोत्तरशततमोऽध्याये श्रीशनैश्चरनामस्तुतिः